सर्वेभ्यः नमो नमः। अद्य हम अनिल कुमार शर्मा, प्राध्यापक है, राजकीय वरिष्ठोपाध्याय, संस्कृत विद्यालय विराटनगरम। भवतः सर्वान् संस्कृत वाङ्मयादर्शः द्वितीय भागः इति नामधेयस्य वरिष्ठोपाध्याय कक्षायाः पुत्रपुस्तकस्य नीतिशतक पाठयामि। नीतिशतकस्य वर्तमानकालांशे भवतां सर्वेषामपि हार्दिकं स्वागतम्। प्रिय छात्राः, नीतिशतके नीतिसम्बन्धिनः शतं श्लोकाः सन्ति। एतेषां यदि श्लोकानां सम्यक् गायनाभ्यासः क्रियते तर्हि एते श्लोकाः कण्ठस्थापि भविष्यन्ति। एतेषु यत् नीतिः अस्ति, या नीतिः अस्ति, सा नीतिः भवद्भिः हृदयङ्गमापि भविष्यति। भवताम् एतेन कल्याणमपि सुनिश्चितं भविष्यति। जीवनस्य पादे पादे एतासां नीतीनाम् आवश्यकता अनुभूयते। अस्तु, वयं प्रारम्भं कुर्मः। नमस्यामो देवाननुहत विधेस्तेऽपि वशगा विधिर्वन्द्यः सोऽपि प्रतिनियतकर्मैकफलदः फलं कर्मायत्तं यदि किममरैकिञ्च विधिना नमस्तत्कर्मभ्यो विधिरपि न येभ्यः प्रभवति। नमस्यामो देवान् ननुहत विधेस्तेऽपि वशगाः विधिर्वन्द्यः सोऽपि प्रतिनियतकर्मैकफलदः फलं कर्मायत्तं यदि किममरैकिञ्च विधिना नमस्तत्कर्मभ्यो विधिरपि न येभ्यः प्रभवति। नमस्यामो देवाननुहत विधेस्तेऽपि वशगाः विधिर्वन्द्यः सोऽपि प्रतिनियतकर्मैकफलदः यत्कल्फलं कर्मायत्तं यदि किममरैकिञ्च विधिना नमस्तत्कर्मभ्यो विधिरपि न येभ्यः प्रभवति। प्रसंगः अस्ति अस्य श्लोकस्य। कवि अत्र कर्मणः महत्त्वं प्रतिपादयति। कर्मणः किं महत्त्वमस्ति इति बहु सम्यक्तया अत्र वर्णयति कविः। पदच्छेदं कुर्मः। नमस्यामः, नमस्यति, नमस्यतः, नमस्यन्ति। उत्तम पुरुषे अस्ति। नमस्यामि, नमस्यावः, नमस्यामः। उत्तु संधि अस्ति अत्र हर्षस्य द्वारा। देवान् ननु, देवान् ननु हत विधि, हतः विधिः येन सह हत विधि। ईश्वरस्य ब्रह्मणः पर्यायः अस्ति, बहुव्रीहि समासः। तस्य हत विधेः, हतः विधि येन सह हत विधि, तस्य हत विधेः। ते अपि पूर्वरूपम्। वशं गच्छति तच्छीलः वशगः ते वशगाः। उपसमासः अस्ति अत्र। विधिः वन्द्यः, ऋतुसन्धि की प्रत्यांतं पदमस्ति। विधि, निधि, उपधि, संधि, प्रधि इत्यादयः सर्वे पुल्लिङ्गे भवन्ति। सोऽपि सः अपि, सः स स अपि
उत्तपूर्व संधि अस्ति अतरोरत्वतादप्यते पुनः पदान्तगति कर्म प्रतिनियत कर्मैक फलदः प्रतिनियतानि या प्रतिनियम नियतम च तत्कर्म प्रतिनियत कर्म प्रतिनियत प्रतिनियतानि कर्माणि प्रतिनियतानि च तानि कर्माणि प्रतिनियत कर्माणि। कर्म एक फलदः है फलम ददाति तच्छील फलदः पदसमास है फलम कर्मायत्तम कर्मणि आयत्तम कर्मायत्तम यदि किम अमरैः किम च अनुस्वार परसवर्ण अस्ति विधिना नमस्तत्कर्मभ्यः तत्वसन्धि अस्ति यत्र तद् कर्मभ्यः चर्तुमस्ति कर्मभ्यः विधि उत्तसन्धि अस्ति विधि अपि ऋत्वं न येभ्यो प्रभवति अन्वय अस्ति वयम् इति अर्थयोजनाय कुर्मः वयं देवान् नमस्यामः नमस्यामो देवान् क्रियापदमन्ते आगच्छति वाक्ये तु देवान् नमस्यामः वयं देवान् नमस्यामः ननु तेऽपि हतविधेः वशकाः के अपि देवाः अपि विधि वंद्य है सोपि प्रतिनियत कर्मैक फलदः विधि वंद्य है सोपि प्रतिनियत कर्मैक फलदः फलम यदि फलम कर्मायत्तम तर्हि अमरैः किम विधिना च किम तत्कर्मभ्यः नमः विधि अपि येभ्यः कर्मभ्यः न प्रभवति। बहुत्तमः श्लोके अस्ति अस्य व्याख्यानं कुर्मः। वयम् अर्थात वयं मानवाः देवान् इंद्र वरुण अग्नि इत्यादि सुरान् नमस्यामः नमस्कारं कुर्मः प्रणमामः भिन्न भिन्न फल प्राप्तये देवान् नमस्कुर्मः ननु निश्चयेन तेऽपि ते वर्ण्यमानाः इंद्रादयः देवाः अपि हतविधेः हतः विधि येन सह हतविधि तस्य हतविधे अर्थात ब्रह्मणः दग्ध दैवस्य ब्रह्मणः वशगाः वशं गच्छन्ति अधीनाः सन्ति अर्थात ते देवा अपि ब्रह्मणः अधीना सन्ति विधि अर्थात विधाता परमात्मा वंद्य है वंदनीय है किंतु सह विधाता अपि प्रतिनियत कर्मैक फलदः है यानि निश्चित कर्माणि सन्ति तेषां कर्मणामेव निश्चित कर्मणामेव फलानि ददाति प्रतिनियतानि च तानि कर्माणि प्रतिनियत कर्माणि कर्मधारय अस्ति और तदेकं फलं ददाति केवलं निश्चित कर्मणाम एव फलं ददाति अशुभ कर्मणां फलम अशुभम ददाति शुभम दातुं न शक्नोति यानि निश्चित कर्माणि सन्ति नियत कर्माणि सन्ति तेषामेव फलानि ददाति सैपि विधाता अपि प्रतिनियत कर्मैक फलदः अस्ति अर्थात शुभाशुभ कर्मानुसार निश्चित फल प्रदाता अस्ति शुभस्य कर्मणः शुभमेव दातुं शक्नोति अशुभस्य कर्मणः अशुभमेव दातुं शक्नोति अशुभ कर्मणः शुभम दातुं न शक्नोति शुभ कर्मणः अशुभ फलं दातुं न शक्नोति सैपि नियमैः बद्धः अस्ति तथा च यदि चेत फलं परिणामं कर्मायत्तमस्ति कर्माधीनमस्ति तर्हि अमरैः देवैः किं प्रयोजनं विधिना ब्रह्मणा च किं प्रयोजनम् अर्थात नास्ति किमपि प्रयोजनं तस्मात् कारणात् अतः कर्मेभ्यः कर्तव्येभ्यः एव नमो नमः नमस्कारः येभ्यः कर्मभ्यः विधि अपि साक्षात् भाग्यमपि विधाता अपि
न प्रभवति समर्थः नास्ति। अत्र कविः वर्णयति यत् वयं सुरान् प्रणमामः किन्तु ते देवा अपि निश्चयेन दग्धदेवस्य ब्रह्मणः वशवर्तिनः सन्ति, अधीनाः सन्ति। अतः विधि वंदनीय किंतु सोपि स्वीकृत शुभाशुभ कर्मानुसारी निश्चित फल दाता विद्यते। यदि फलम कर्माधीनम एव अस्ति तर्हि देवैः विधात्रा वा कः लाभः किं प्रयोजनम्। अतः कर्मभ्यः एव नमो नमः नमस्कारः। यानि कर्माणि ब्रह्मापि अन्यथा कर्तुं न शक्नोति। बहु उत्तमः श्लोकः अस्ति। पूर्वं भाग्यं बलवत् भवति अथवा कर्म बलवत् भवति एतस्य बहु पूर्वं चर्चा कृता। इदानीं सारांशरूपेण साररूपेण अस्मिन् श्लोके सम्यक् वर्णितमस्ति यत् वयं देवानां पूजां कुर्मः, ते देवापि ईश्वरस्य ब्रह्मणः एव वशवर्तिनः सन्ति। तर्हि ब्रह्माजी वन्दनीय अस्ति किन्तु सः अपि अस्माभिः यानि शुभाशुभ कर्माणि क्रियन्ते तेषामेव निश्चित फलानां निश्चित कर्मणामेव फलानि ददाति। सः अपि विवशे अस्ति, इच्छानुसारं फलं दातुं न शक्नोति। यदि फलानि सर्वाणि कर्माधीनानि एव सन्ति तर्हि देवाः पुनः विधाता किं करिष्यति। अतः अन्ततो गत्वा कर्माणि एव बलवत्तराणि, कर्मभ्यः एव नमस्कारः। यानि कर्माणि ब्रह्मा अपि अन्यथा कर्तुं न शक्नोति। प्रिय छात्राः, एतेन सारः आगतः, निष्कर्षः स्पष्टः यत् कर्माणि एव यदि बलवत्तराणि सन्ति तेषां फलानि ईश्वरः अपि अन्यथा कर्तुं न शक्नोति। यदि भवन्तः उत्तमम् आचरणम् उत्तमं कर्म करिष्यन्ति तर्हि निश्चित रूपेण सुनिश्चितम् उत्तमम् एव फलं प्राप्स्यन्ति। कश्चन छात्रः बाल्यकालादारभ्य यावत् पठति तावत् बहु श्रमम् आचरति, तस्य जीवनं सुखमयं भविष्यति एव, अत्र संशयः नास्ति। ईश्वरः फलं दातुं विवशः। व्याकरणं वशगाः वशं गच्छन्ति तच्छीलः वशगाः वशगम डे प्रत्यय अस्ति। अत्र वन्द्यः वन् धातु यत् प्रत्यय अस्ति वन्द्यः। कर्मायत्तं कर्म आयत् तय प्रत्यय, ठीक है ना। विधिर्विधाने दैवेपि इत्यमरः, विधाता विश्वसृड विधि एते पर्यायः। अमरा अजरा देवा स्त्रीदशा विबुधा असुराः। अजर अमर निर्जर देवः त्रिदशा विबुधा असुरा पर्याय शिक्षणी संदेह। अत्र सारांशः वर्णिते अस्ति तो सार अलंकारः अपि अस्ति। ब्रह्मा येन कुलालवन्नियमितो ब्रह्मांड भाण्डोदरे विष्णुर्येन दशावतार गहने क्षिप्तो महासंकटे रुद्रो येन कपालपाणिपुटके दीक्षाटनं कारितः सूर्यो भ्राम्यति नित्यमेव गगने तस्मै नमः कर्मणे ब्रह्मा येन कुलालवन्नियमितो ब्रह्मांड भाण्डोदरे विष्णुर्येन दशावतार गहने क्षिप्तो महासंकटे रुद्रो येन कपालपाणिपुटके भिक्षाटनं कारितः सूर्यो भ्राम्यति नित्यमेव गगने तस्मै नमः कारिणे। अत्र शार्दूल विक्रीडितं छन्दः अस्ति, बहु गेयं छन्दः। अस्य प्रसङ्गः अस्ति
प्रस्तुते श्लोके कविः वर्णयति यत् कर्म सर्वेषां ब्रह्मादीनां देवानां नियामकमस्ति। अर्थात समेपि देवाः कर्म बंधनेन बद्धाः तेपि कर्माणि आचरन्ति। एतत् बहु सम्यक्तया अत्र वर्णनं कृतमस्ति महाकविना। पदच्छेदः ब्रह्मा प्रियधातु मन् करणेन ब्रह्मन् भवति, तस्य प्रथमा एकवचने भवति ब्रह्मा ब्रह्माणो ब्रह्माणाय ब्रह्मा इति भवति। येन कुलालवत् उपमालङ्कारः अपि अस्ति अत्र, कुलालवत् नियमितः, कुलालवत् नियमितः येरुन्नासिक के द्वारा अनुनासिक संधि तेस्थाने दय भवति, दकारस्य पुनः नकार भवति, नियमितः। ब्रह्मांड भाण्डोदरे ब्रह्मणे अंडम ब्रह्मांडम ब्रह्मांडम एव भाण्डम ब्रह्मांड भाण्डम ब्रह्मांड भाण्डस्य उदरे ब्रह्मांड भाण्डोदरे इति अत्र समासः अस्ति। विष्णुर्येन ऋत्वं विष्णुरि धातु नु प्रत्ययकरणेन विष्णु भवति, विष्णुत्व संधि भवति, नकारस्य नकारः भवति सकारयोगेन। विष्णुः येन विष्णुर्येन ऋत्व संधि। दशावतार दश चेते अवताराः दशावताराः, दश अवतारा दशावताराः। दशावतार गहनम दशावतार एव गहनम तस्मिन् दशावतार गहनम। क्षिप्तः महासंकटे उत्तरसंधि अस्ति, महच्च तत्संकटं महासंकटं तस्मिन् महासंकटे कर्मधारः अस्ति अत्र। रुद्रः येन उत्तरसंधि कपाल पाणिपुटके, कपालः कपालं पाणौ यस्य स कपालपाणि, कपालपाणि एव पुटकं कपालपाणिपुटकं, कपालम एव पाणिपुटकं कर्मधारः अस्ति अत्र। कपालम एव पाणिपुटकं कपालपाणिपुटकं तस्मिन् कपालपाणिपुटके। भिक्षाटनं कारितः, भिक्षायै अटनं भिक्षाटनं चतुर्थी समासः। सूर्यः भ्राम्यति उत्वं नित्यम् एव गगने तस्मै नमः कर्मणे। अत्र पुनः कर्मणाम् एव महत्त्वम् आगतमस्ति। अन्वयः येन अर्थात येन कर्मणा कर्म द्वारा ब्रह्मा विधाता ब्रह्मांड भाण्डोदरे ब्रह्मांड रूपी यत् भाण्डमस्ति पात्रमस्ति तस्य उदरे मध्यभागे ब्रह्मांडे कुलालवत् कुंभकारवत् नियमितः नियोजितः अस्ति। अर्थात कर्म द्वारा एव ब्रह्माजी भवति। कोऽपि जीवः ब्रह्मा भवितुं शक्नोति यदि कर्माणि उत्तमानि भवन्ति चेत्। ब्रह्मपद योग्यानि यदि कर्माणि भवन्ति तर्हि कोऽपि जीवः ब्रह्मा भवितुं शक्नोति। तो येन कर्मणा ब्रह्मा अपि ब्रह्मा सेपि ब्रह्मांड भाण्डोदरे समस्त जगत भाण्ड मध्ये समस्त संसारे कुलालवत् कुंभकारवत् नियमितः नियोजितः। येन कर्मणा विष्णु भगवान विष्णु नारायणः दशावतार गहने क्षिप्तः। दश ये अवतारा सन्ति मत्स्य कूर्मादयः, मत्स्यावतारः कूर्म वराह नृसिंह वामन परशुराम राम कृष्ण इति अवतारा सन्ति। एतेषु अवतारेषु क्षिप्तः पातितः, येन कर्मणा एव पातितः। महासंकटे महासंकटे पातितः अर्थात येन कर्मणा भगवान नारायण अपि दश मत्स्यादि अवतार गभीरे महासंकटे महाक्लेश पदे कर्मणि क्षिप्तः पातितः। येन कर्मणा रुद्रः महादेव अपि कपाल पाणिपुटके कपाल रूपी ब्रह्मांड ब्रह्ममुंड रूपी भिक्षा पात्रे
समस्त ब्रह्मांडम तस्य मुंडमस्ति। ब्रह्ममुंड रूपी भिक्षापात्रे भिक्षाटनम भिक्षार्थ भ्रमणम कारितः नियोजित। अर्थात ब्रह्मा विष्णु महेश एते त्रिदेवा अपि कर्म बंधने बद्धाः। येन कर्मणा सूर्य है, भास्कर है, दिनकर है, नित्यमेव सर्वदा एव गगने आकाशे भ्राम्यति भ्रमणम करोति परिव्रजते तस्मै सकल नियामके कर्मणे कर्म विशेषाय नमः नमो नमः अस्तु नमस्कारः अस्तु। एतेन श्लोकेन एतत् वर्ण्यते यत् ब्रह्मा विष्णु महेश पुनः सूर्यः एते सर्वेपि देवाः कर्म बंधनात् एव बद्धाः, कर्म बंधन बद्धाः, कर्मणा बद्धाः। एतेपि यदि कर्म द्वारा बद्धाः सन्ति तर्हि वयं तु सामान्य तेषाम् अंशभूताः जीवाः एव। वयं तु निश्चित रूपेण कर्म बंधनात् बद्धाः स्म एव, कर्म बंधन बद्धाः स्म एव। अतः भाग्यम दास्यति भाग्येन एवं भविष्यति इति कथनापेक्षया कर्माणि एव आचरणीयानि, पठनम एव करणीयम्। प्रिय छात्राः पठनं करिष्यन्ति, परिश्रमं करिष्यन्ति, कर्माणि करिष्यन्ति, निश्चितं तस्य फलम् उत्तमं भविष्यति। अत्र कर्मण महत्वं प्रतिपादयन् कवि भणति कथयति यत् सृष्टिकर्ता ब्रह्मा येन कर्मणा कुंभकार सदृश ब्रह्मांड रूप पात्र निर्माणे नियोजितः। मानव रूपाणि भिन्न भिन्न पात्राणि नियोजयति। यथा कश्चन कुंभकारः विविध पात्राणि नियोजयति, निर्मापयति, निर्माति, तत्समानमेव ब्रह्मापि विविध जीव रूपी पात्राणि निर्माति। एतस्मिन् कर्मणि नियोजितः अस्ति परब्रह्मणा। तत्र मूलं किमस्ति? कर्माणि एव। येन कर्मणा योगेश्वर नारायण कष्टमये दश मत्स्यादि अवतार धारणे सन्नियोजितः। येन कर्मणा महादेव शिव ब्रह्म मुंड रूप भिक्षापात्रे भिक्षार्थम भ्रमणं कारितः। येन कर्मणा भगवान दिवाकर आकाशे सततं भ्रमण कार्ये नियोजितः। तस्मै सर्वसमर्थाय कर्म विशेषाय। कर्म अस्ति सर्वसमर्थम। तादृशाय प्रणामः नमस्कारः। व्याकरणं ब्रह्मांडम एव भाण्डम कर्मधारय कुलालवत् कुलालेन तुल्यः। नियमित नियम निच तय प्रत्यय नियमितः। विष्णु विसर्गी धातु नु प्रत्यय विष्णु। ष्टुत संधि मध्य दशावतार गहने दशावताराः तैः एव गहनम्। अवत्री घय करणेन अवतारः। अवत्री अप मध्ये भी भवति अवतरः भवति अवतारः। एतदेव अस्ति अवतारः। अत्र तु ऋदोरप् अवतरः अवस्तरः। क्षिप्तः क्षिप धातु तय प्रत्यय। अत्र तेन क्षिप धातु तय प्रत्यय क्षिप्तः। भिक्षाटनम भिक्षा भिक्षायै अटनम भिक्षाटनम अटलुडन्तं पदम। ब्रह्मात्मभू सुरज्येष्ठः परमेष्टि पितामहः अमरः। कुंभकार कुलाल स्यात्। कुंभकार कुलाल पर्यायो। सर्वमावपनम भाण्डम सर्वम आवपनम भाण्डम। पात्रामत्रम च भाजनम पात्रम अमत्रम भाजनम आवपनम भाण्डम। ये पर्याय सन्ति। संकटम नातु संवाद है। संकटम संवाद। गहनम वन दुःखयो इति पर्याय है। शार्दुल विकीर्तम। अत्र हेतु अस्ति श्लोके। हेतु इत्युक्ते कर्म। सर्वेषां वाक्यानां चतुर्णामपि वाक्यानां यद् हेतु अस्ति कर्म अस्ति तत् वाक्यार्थ रूपेण वर्णितमस्ति। अतः अत्र काव्यलिंगम अलंकारः है। नैवाकृतिः फलति नैव कुलं न शीलं
विद्यापि नैव न च यत्नकृतापि सेवा भाग्यानि पूर्वतपसा खलु सञ्चितानि काले फलन्ति पुरुषस्य यथैव वृक्षा नैवाकृतिः फलति नैव कुलं न शीलं विद्यापि नैव न च यत्नकृतापि सेवा भाग्यानि पूर्वतपसा खलु सञ्चितानि काले फलन्ति पुरुषस्य यथैव वृक्षा। वसंत तिलका नामकं छन्दः अस्ति प्रिय छात्रात्र। उक्ता वसंत तिलका तब जा जगौ गए उक्ता वसंत तिलका तब जा जगौ गए उक्ता वसंत तिलका तब जा जगौ गए उक्ता वसंत तिलका तब जा जगौ गए। प्रसंगः अस्ति अस्य। अत्र कविः प्रतिपादयति यत् पुरुषेण पूर्वकृतानि पुण्यकर्माणि एव यथा समयं फलन्ति। अर्थात भाग्य निर्माणं यद् भवति तद् भाग्य निर्माणं कर्मभिः एव भवति। पूर्वं यानि अस्माभिः पुण्यानि कर्माणि कृतानि तानि एव वर्तमाने सौभाग्यरूपेण फलन्ति इति अत्र बहु सम्यक्तया कविना वर्णितमस्ति। पदच्छेदं कुर्मः। न एव नैव वृद्धि अस्ति एव आकृति एवाकृति दीर्घः आंगुपसर्ग पूर्वक क्री धातु तीन करणेन आकृति इति शब्दः भवति। फलति लटि प्रथम पुरुषैक वचने रूपम न एव वृद्धि कुलम न शीलम। विद्या अपि विद् धातु क्यप करणेन टावन्तं पदम विद्या भवति और दीर्घ संधि मध्ये विद्या अपि विद्यापि। न एव वृद्धि न च यत्न कृता यत्नेन कृता यत्न कृता तृतीय समासः अस्ति। कृता अपि दीर्घः सेवा। भाग्यानि पूर्व तपसा पूर्वेण तपसा या पूर्वं च तत्तपः पूर्व तपः तेन पूर्व तपसा कर्मधारः अस्ति। खलु संचितानि काले फलन्ति पुरुषस्य यथैव वृक्षा। उपमालंकारः अपि अस्ति अत्र। यथा एव यथैव वृद्धि अस्ति अत्र वृक्षाः। अन्वयं कुर्मः। आकृतिः नैव फलति नैवाकृति फलति। आकृतिः कर्तृपदमस्ति। नैव फलति कुलं नैव फलति शीलं न फलति विद्यापि नैव फलति। तो फलति फलति इति क्रियायाः सर्वत्र अन्वयः अस्ति। तो दीपकलंकारः अपि क्रिया दीपकः अपि अस्ति। दीपकलंकारः अपि अस्ति उपमा अपि अस्ति अत्र। न च यत्न कृतापि सेवा यत्न कृता सेवापि न फलति किंतु पूर्व तपसा संचितानि पुरुषस्य भाग्यानि काले फलन्ति खलु यथा एव वृक्षाः फलन्ति। व्याख्यानं कुर्मः। प्रिय बालकाः पुरुषस्य मनुष्यस्य आकृति शरीरस्य स्वरूपं कश्चन पुरुषः अतीव सुन्दरः अस्ति। कश्चन पुरुषः बहु सुन्दरः किंतु सुंदर आकृति अपि नैव फलति फलस्य कारणं न भवति। कुलं न तस्य वंशः फलति फलस्य कारणं भवति। न तस्य शीलं सदाचारः फलति फलस्य कारणं भवति। विद्यापि नैव वेदादि शास्त्र ज्ञानमपि फलस्य कारणं न भवति। न च यत्न कृता प्रयत्न पूर्वकं कृता सेवा अपि परिचर्या अपि न फलति किंतु पूर्व तपसा पुराकृत सुकृतेन पुण्यकर्मणा संचितानि प्राचीन काले पूर्व काले पूर्व समये यानि सुकर्माणि कृतानि सन्ति तो तेन सुकर्मणा सुकृतेन संचितानि एकत्रीकृतानि संग्रहितानि पुरुषस्य मनुष्यस्य भाग्यानि दृष्टानि भागदेयानि काले समयोपरि यथा समयं फलन्ति फलं ददति ददाति दत्तः ददति
बहुवचने पदमस्ति खलु। निश्चयेन यथा एव वृक्षाः, यथा वृक्षाः समये एव फलं यच्छन्ति फलन्ति तद्वत्। एतस्य भावार्थः अस्ति अत्र भाग्यस्य महत्त्वं प्रतिपादयन् कवि वर्णयति यत् मनुष्यस्य रूपसौन्दर्यं कुलीनता सदाचारे ज्ञानं तथा महता प्रयत्नेन कृता सेवा अभिष्ट फल प्रदाने समर्थाः न भवन्ति अपितु पूर्व तपसा योग बलेन संपादितानि पुरुषस्य भाग्यानि एव अनुकूल समये इष्ट फलं प्रयच्छन्ति यथा वृक्षाः यथोचित समये फलप्रदाः भवन्ति। एतस्य तात्पर्यम् एतदेव अस्ति यत् भाग्य निर्माणं कर्म द्वारा भवति। पूर्वजन्मनि पूर्वसमये यानि उत्तमानि कर्माणि अस्माभिः कृतानि सन्ति तेषां कर्मणाम् एव फलं सौभाग्यमस्ति तेषां फलम् इदानीम् अस्माभिः प्राप्यते। तदेव अत्र बहु सम्यक्तया वर्णितमस्ति। व्याकरणम् आङ् क्रीक् तेन विद्या विधातु क्यप टापि रूपं यत्नेन कृता यत्न कृता तृतीय समासः समचित तय प्रत्यय बहुवचने तानि संचितानि न एव वृद्धि अस्ति यथा एव वृद्धि अस्ति। कोशः अस्ति अत्र आकार विहितांकृति आकार विंगिताकृति दैवं दिष्टं भागदेयं भाग्यम ये पर्याय वसंतिल का छंद है। उपमा दीपक अत्र अलंकार। अस्तु सर्वेभ्यः नमो नमः। वयं पुनः अग्रिम कालांशे मिलामः। तावत् सर्वेभ्यः नमो नमः।